ओं नमो भगवते रुद्राय हरिः ओं नमस्ते रुद्रमन्यव उतोत इषपे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यात इषुः शिवतमा शिवं बभूवते धनुः शिवाचरभ्यायात पतया नो रुद्रमृडया याते रुद्रशिवा तनूरघोरा पापकाशिनी तजानस्तनुपाशन्तमया गिरिशन्ताभिचाकचैः यामि शृङ्गिरिशन्तहस्ते बिभर्जस्तवे शिवाङ्गरित्रतां कुरुमाहिंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मकं सुमना असत् अध्यवो जगधिवक्ता प्रथमो दैव्योऽभिजग अहेगिश्च सर्वाञ्जम्भयन् सर्वाश्च यातुधान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेवागुं रुद्राभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेड ईमहे असौ योपसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशं नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानोघं तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्ज्यां याश्च ते हस्त इषवः पराता भगवो वपा अपतत्यधनुस्त्वगं सहस्राक्षशते शुथे निषेर्य चल्यानां मुखा शिवो नः सुमना भपा विज्यं धनुः कपर्दिनो विशल्यो बाणवागुम् उता अनेकं नस्येकवाभुरस्य निषङ्गतिः याते केतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिध्वजा नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यान्तवधन्वने परिते धन्वनो घेतिरस्मान् दृणत्व विश्वतः अथो यैषुधिस्तवारे अस्मन्निधे हितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे नान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बभ्रुजाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय प्रतापिने क्षेत्राणां पतये नमो वत्सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय क्षाणां पतये नमो नमो भुवन्तये पारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय पावते हर्त्वनां पतये नमः नमः सकमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे तेनानां
पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो पञ्चते स्थायूनां पतये नमो नमो निचेरपे परिचरायारण्यानां पतये नमो नमस्त्रकारिभ्यो जिघागुं सद्भ्यो मुष्टतां पतये नमो नमो शिवभ्यो नक्तञ्जरद्भ्यः प्रगन्तानां पतये नमो नमो उष्णेषिणे गिरिजराय गुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः सपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नव आद्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रगुंहतेभ्यश्च वो नमो नमो गृच्छेभ्यो गृच्छपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहेभ्यश्च वो नमो नमस्तक्षभ्यो रथगारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च त्रिकण्ठाय च नमः कपर्दिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शुरधन्वने च नमो गिरिशाय च पिविष्टाय च नमो मेढष्टपाय च सुमते च नमो कृस्पाय च वामनाय च नमो बृहते च बर्हीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आचवेदाजिलाय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्व्याय च वस्तन्याय च नमः स्रोतश्चाय च द्वेप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो क्षमाय च प्रगल्भाय च नमो जघन्याय च बुद्धियाय च नमः स्वोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसाम्याय च नमो न्याय च क्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूलाय च बभुण्डते च नमो वर्मिणे च वरोधिने च नमो बिर्मिणे च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च धनञ्जाय च नमो धृष्टवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो ऋषङ्गिणे च सुधिपते च नमस्तीक्ष्णे च वेदायुधिने च नमस्पायुधाय च सुधन्वने च नमः स्तुत्याय च पथ्याय च नमः काट्याय च नेप्याय च नमः सोद्याय च सदस्याय च नमो दाद्याय च वैषन्दाय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईर्ध्याय च तप्याय च नमो आत्याय च रेश्म्याय च नमो वास्त्रभ्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च योभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्ते
कीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः शक्ष्याय च प्रेम्याय च नमस्तिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रबध्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुनस्तये च नमो ष्ठ्याय च गृह्याय च नमः तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागम्यव्याय च रजस्याय च नमः सृष्ट्याय च हरित्याय च नमो गोप्याय च लप्याय च नमः ऊर्ध्याय च सूर्याय च नमः पर्ण्याय च पर्णजद्याय च नमोपगुरबाणाय च भिक्षते च नमः आक्षिदते च प्रक्षिदते च नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजिन्वत्केभ्यो नमः निर्गतेभ्यो आमेवत्केभ्यः त्रापे अन्धसस्पते दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मारोपो येषां किञ्चनामत् याते रुद्रशिवा तनूर्शिवा विश्वाभेषणी शिवा रुद्रस्य भेषणी तया नो मृडजीवते यमागं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रपरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृधि क्षयद्वीराजयमसा विधेमते यच्छञ्जयोश्च मनुरायजे पिता दुदश्याम तव रुद्रप्रणीतो मानो महान्तमुदमानो अर्भकं मान उक्षन्तमुदमान उक्षितं मानो वधीः पितरं नोतपातरं प्रियामानस्तनुवो रुद्रवीरिः मानस्तोकेतनजेवानायुषिमानो गोषुमानो वेषुरीरिषः वीरान् मानो रुद्रभामितोपधीरविष्मन्तो नमसा विधेमते आरात्ते गोघ्रौतपूरुषघ्रे क्षयद्वीराय सुन्दवस्पेते अस्तु रक्षा च नो अधिकदेव ब्रूत्यथा च नः शर्म यच्छद्विपरः त्वहि श्रुतं गर्तसतं युवानं मृगन्नभीयपपहत्वमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निपवन्तु सेनाः परिणो रुद्रस्य हेतृप्रणक्तु परित्तेषश्च दुर्मतिलखायोः अतस्थिरा भगवध्यस्तनुष्वभेड्भस्तोकायतनजाय मृडया मेढुष्टमशिवतमशिवो न सुवना भव परमे वृक्षायुसन्निधाय वृत्तिं वसानाचरपिनाकं बिभ्रदागहि विगिरितविलोहितनवस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्नवस्पन्निभवन्तु ताः सहस्राणि सहस्रथा बाहवोस्तव हेतयः तासामीशानो भगवः पराचेदाबुधागृधे सहस्राणि सहस्रशोजे रुद्रा अधिभूम्यां तेषागं सहस्रयोजने वहन्तानि तन्मसि अस्मिन्नहत्यण्डरेऽन्तरिक्षे भवाधि नीलग्रीवाचितिकण्ठाक्षर्वाधाक्षमादराः नीलग्रीवाचितिकण्ठादिवगं रुद्रा उपश्रिताः ये वृक्षेषु सुस्पिञ्जरा नीलग्रीवाभिलोकिताः ये भूतानामधिपतजो विजिगासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतोचनान् ये पथाम्बतिरक्षजैलभृदायव्युतः ये तीर्थानि प्रचरन्ति त्रिकावन्तोरिषङ्गिणः य एतावन्तश्चभूयागं पश्यदिशो रुद्रावितस्थिरे शागं सहस्रयोजने वसन्वानि तन्मसे नवो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिविजेशावन्तं वातो वर्षविजवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतेचेर्दशोदेचेर्दशोर्ध्वा नमस्ते नो मृडजन्तु तेजन्ति विश्वायश्च नो द्वेष्टितं वोचं भेदधामि ॐ वकञ्यजामके सुगन्धिं पुष्टिवर्धनं उर्वारुकविबन्धनान् मृत्योर्मुक्षीयमामृतात् ये ते सहस्रमयुतं पाशा मृत्यो मर्त्याय घन्तवे तान् यजस्य वायया सर्वा नवयजामहे मृत्यवे स्वाहा ॐ नमो भगवते
भगवते रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शञ्चवे वजश्चवे प्रियञ्चवे नुगावश्चवे गावश्चवे सोमरश्चवे भद्रञ्चवे वेदश्चवे वस्यश्चवे यशश्चवे भगश्चवे द्रविणञ्चवे यन्ताचवे हर्ताचवे क्षेमश्चवे धृतिश्चवे विश्वञ्चवे वहश्चवे मिच्चवे जात्रञ्चवे सोश्चवे प्रसोश्चवे धीरञ्चवे लजश्चवर्तञ्चवे वृतञ्चवे लक्ष्मञ्चवे नावजश्चवे देवादश्चवे दीर्घायुक्तञ्चवे नवेत्रञ्चवे भजञ्चवे सुखञ्चवे शयनञ्चवे दोषाचवे सुदिनञ्चवे ॐ शान्ति शान्ति शान्तिः मम मृत्युर्नश्यत्वायुर्वर्धता हर नमः पार्वतीपतये हर हर महादेव